ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ तपोभिक्षीणपापानां शान्तानां वीतरागिणां मुमुक्षूणामपेक्षोऽयम् आत्मबोधोऽभिधीयते। षष्टितमः श्लोकः। ततः उच्चारणमेकवारम्। यद्भासा भासतेर्कादिर् भास्यैर्यत्तु न भास्यते येन सर्वमिदं भाति तद्ब्रह्मेत्यवधारयेत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। जगद्विलक्षणं ब्रह्म ब्रह्मणोऽन्यन्न किंचन मध्ये एकः श्लोकः स्वयमन्तर्बहिर्व्याप्य भासयन्नखिलं जगत् ब्रह्म प्रकाशते वह्निः प्रतप्तायस पिण्डवत्। जगद्विलक्षणं ब्रह्म ब्रह्मणोऽन्यन्न किंचन
ब्रह्मणोऽन्यत्किञ्चन ब्रह्मान्यद्भाति चेन्मिथ्या ब्रह्मान्यभाति मिथ्या यथा मरुमरीचिका यथा मरुमरीचिका दृश्यते श्रूयते यद्यत् दृश्यते श्रूयते यद्यत् ब्रह्मणोऽन्यन्न तद्भवेत् ब्रह्मणोऽन्यन्न तद्भवेत् तत्त्वज्ञानाच्च तद्ब्रह्म तत्त्वज्ञानाच्च तद्ब्रह्म सच्चिदानन्दमद्वयम् सच्चिदानन्दमद्वयम् एवम् अत्र सूचितम् अस्माकं पुरतः इन्द्रियादिभिः मनसा अथवा बुद्ध्या यत् किमपि अनुभूयते जगति विद्यमानं सर्वं यत् किमपि दृश्यते तत्र यदि विचारं कुर्मः तर्हि तेन विचारेण एतत् ज्ञायते यत् दृश्यमानं यत् किमपि अस्ति तत् ब्रह्म विहाय अन्यत् किमपि नास्ति। ब्रह्म विहाय अन्यत् किमपि नास्ति इत्युक्ते ब्रह्म एव अस्ति, परं ब्रह्म एव अस्ति इति कथन समये तत्र विवेकस्य विवेचनस्य आवश्यकता भवति। अन्यथा ये पदार्थाः दृश्यन्ते ते सर्वेपि पदार्थाः नश्वराः सन्ति, ते उत्पन्नाः सन्ति इति अस्माकं स्वाभाविकं ज्ञानम् अस्ति। यदि उत्पन्नाः नश्वराः ते पदार्थाः तदा अनुत्पन्नम् अजम् अविनाशी यत् ब्रह्म अस्ति तत् ते पदार्थाः ब्रह्म कथं भवितुमर्हन्ति। अस्माकं देहमधिकृत्य पश्यामः चेत् देहः अपि नश्वरः अस्ति, नश्यते, अविनाशी नास्ति। एवं चेत् देहः उत्पद्यते अपि। एवं एषः देहः अपि कथं ब्रह्म भवितुमर्हति? ब्रह्म नास्ति एव। ओपन कार्यमासीत् इदानीं समाप्तम्। देहः अपि नश्वरः एव अस्ति, परं देहे यमधिकृत्य देहः इति उच्यते। ब्रह्म आत्मा चैतन्यं तत्तु न नश्यते, अविनाशी अस्ति, तदेव ब्रह्म तदेव चैतन्यं। विवेकेन तत् ज्ञातव्यं भवति। एवमेव यत्किमपि ज्ञायते यत्किमपि श्रूयते यदि विचारं कुर्मः यस्यापि पदार्थस्य ज्ञानं भवति विचारेण सह पदार्थः इति यद्यपि अनुभूयते तथापि सह पदार्थः तु केवलम् एतस्मिन् अधिष्ठान चैतन्ये ब्रह्मणि आरोपितः अस्ति। यथा रज्जु सर्पः मृगजलम तद्वत् एव। एवं एतेन प्रकारेण उपनिषद वाक्यैः यदि सम्यक्तया विचारं कुर्मः तर्हि यस्य कस्यापि वस्तुनः ज्ञानं भवति तत्सर्वं यस्य कस्यापि वस्तुनः ज्ञानम् इत्युक्ते इन्द्रियादिभिः ज्ञानमस्ति। चक्षुद्वारा यत्किमपि ज्ञायते, श्रोत्रद्वारा यत्किमपि ज्ञायते श्रुत्वा, एवं इन्द्रियादिभिः यत्किमपि ज्ञानं भवति तत्सर्वं तस्य किंचित् विवेकं कुर्मः चेत् अधिष्ठान चैतन्यम् एव तत्र अस्ति। अधिष्ठान चैतन्ये एव तत्तद्रूपेण जगति सर्वं
भासते इत्यर्थः। अतः तत्त्वज्ञानात् तस्य किं तत्त्वं यत्किमपि ज्ञायते ये केऽपि पदार्थाः तस्य किं तत्त्वं तत् एकवारम् अवलोक्यते चेत् परिणामतः किमस्ति तत् ब्रह्म विहाय अन्यत् किमपि नास्ति। अतः यद्यद् दृश्यते यद्यद् श्रूयते स्पर्शद्वारा यद्यद् ज्ञायते अथवा अन्यैः इंद्रियैः मनसा बुद्ध्या यत् यत् ज्ञायते तत्सर्वं ब्रह्म एव। ब्रह्म विहाय अन्यत् किमपि नास्ति। कथं तद् ब्रह्म तत्त्वज्ञानात् अर्थात तस्य किं तत्त्वम् इति विचारः क्रियते चेत् तद् ब्रह्म एव। ब्रह्म एव इत्युक्ते सच्चिदानन्दम् अद्वयं ब्रह्म एकमेव इति। अर्थात सद्रूपेण तस्य सत्ता चिद्रूपेण तस्य बोधः तदैव आनन्दरूपेण तस्य उपयोगिता सर्वपदार्थस्य। अतः सच्चिदानन्दः इत्येव तस्य परमात्मनः स्वरूपदृष्ट्या एतत् अभिधानम् उच्यते। अन्यथा परमात्मनः तु अभिधानमस्ति ओम इति ओंकारः एव। एवं इति उक्त्वा इदानीं प्रकरणस्य समाप्तिं प्रति भगवान् भाष्यकारः शङ्कराचार्यः गच्छन् अस्ति। अग्रिमश्लोकं पश्यामः। सर्वगं सच्चिदात्मानं ज्ञानचक्षुर्निरीक्षते अज्ञानचक्षुर्नेक्षेत भास्वन्तं भानुमन्धवत् सर्वगं सर्वगम सच्चिदात्मानं ज्ञानचक्षुः निरीक्षते। यह ज्ञानचक्षुः ज्ञानचक्षुः अर्थात चर्मचक्षुः इति एकं ज्ञानचक्षुः इति एकं। चर्मचक्षुषा सर्वेपि पदार्थाः अनुभूयन्ते ज्ञायन्ते। तेषां पदार्थानां तत्त्वं यदा विचारयामः तत् तत्त्वम् अर्थात यत् दृश्यते तत् तथा नास्ति। तत् कथमस्ति तत्तु मिथ्या एव वास्तविकं यदस्ति तत् परमात्मा एव इति ज्ञानचक्षुषा। अर्थात सर्वत्र सर्वगम सर्वत्र गच्छति इति सर्वगः तं सर्वगम सच्चिदानन्दात्मानं सर्वगः सच्चिदानन्दात्मा कथं निरीक्षते ज्ञानचक्षुः ज्ञानचक्षुभिः निरीक्षते। अर्थात ज्ञानेन तत्त्वज्ञानेन। अज्ञानचक्षुर्नेक्षेत अज्ञानचक्षुषा वयं परमात्मानम् अवगन्तुम् अनुभवितुमपि न शक्नुमः। यद्यपि अस्माकं स्वस्य देहः एतस्मिन् देहे एव परमात्मनः एव कारणात् देहः देहः इति भवति। देहे चैतन्यता प्राप्यते अन्यथा देहः स्वयं जडः। एतस्मिन् देहे विद्यमानानि सर्वाणि अंगानि एतस्मिन् देहे विद्यमानं सूक्ष्मदेहः अपि तदपि जडत्वेनैव विद्यते। तस्मिन् सूक्ष्मदेहे विद्यमानानि सर्वाणि इन्द्रियाणि कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि तदपि जडस्यैव कार्यमस्ति पंचभूतानामेव कार्यमस्ति तेषां तत्त्वानाम्। अतः भूतभौतिकमिति उच्यते। आहत्य बुद्धिः इत्युक्ते अंतःकरणम् इत्यादिकं सर्वं जडमेव। परन्तु तस्मिन् जडे चैतन्यता यदस्ति तत् परमात्मनः एव चैतन्यम्। अतः परमात्मनः चैतन्यात् एव अर्थात परमात्मनः एव तेषु
एतेषु सर्वेषु चैतन्यत्वं भवति। अतः एतदपि वयं कदा अनुभवामः? अन्यथा जडमेव चेतनमिति पश्यामः। देहः एव चेतनत्वेन ज्ञायते। तस्मात् किं भवति? जडस्य ये धर्माः सन्ति तान् धर्मान् अपि आरोपयामः स्वस्य उपरि। अतः जडः देहः तस्य कष्टं स्वाभाविकमस्ति। शीतम् उष्णं प्राप्नोति, दुःखं भवति, श्रान्तता आगच्छति, रुधिरम् अधिकं न्यूनं, देहः अधिकः न्यूनः, मांसखण्डः वर्धते न्यूनं भवति, तेन कृशत्वं स्थूलत्वम्। एतस्मिन् देहे रक्तचापः, ब्लड प्रेशर इत्यादिकं सर्वम्। अतः देहधर्माः, देहस्य देहान्तर्गतानि यानि अपि साधनानि करणानि सन्ति तेषां कारणात् तेषां धर्मान् स्वीकृत्य तद् अस्माकम् उपरि एव, आत्मनः उपरि एव स्थापयित्वा अहं सुखी दुखी, अहं कष्टम् अनुभवामि, अहं शीतम् अनुभवामि, अहम् औष्ण्यम् अनुभवामि इत्यादि अनुभवाः भवन्ति। अतः एतत् सर्वं कथं भवति? तेषां पदार्थानाम् अवलोकनानन्तरम्, एतेषां सर्वेषां ज्ञानानन्तरम्, अनुभवानन्तरं तत् तथैव स्वीकृत्य विवेकः न क्रियते, विचारः न क्रियते, विमर्शः न क्रियते। अतः तदेव अहमिति चिन्त्यते, तस्मिन्नेव तादात्म्यं भवति। तदेव आत्मा इति तदात्मा, तस्य भावः तादात्म्यम्, तदेव तादात्म्यं भवति। एतत् कथं संभवति? अज्ञानचक्षुषा एव। अतः अज्ञानचक्षुः नेक्षेत्। कथं? यथा भास्वन्तः भानुः, सूर्यः प्रकाशितः सूर्यः अस्ति, तं भास्वन्तं भानुं प्रकाशितं सूर्यं कश्चन प्रज्ञाचक्षुः किं जानीयात्? अंधः कश्चन किं जानीयात्? तस्य कृते रात्रिर्वा दिनं वा सर्वमपि समानं भवति। प्रातः सूर्योदयः अभवत् इति तेन अनुमानेन ज्ञातव्यं भवति। प्रातः व्यवहाराः भवन्ति, पक्षिणः कलरवं कुर्वन्ति, जनानां जागरणं भवति, तस्मात् सः अवगच्छेत्। अन्यथा अवगन्तुं तस्य नेत्रयोः तु सामर्थ्यं तत्र नास्ति एव। यद्यपि नेत्रम् अंतर्नेत्रम् अस्ति, अतः अंतर्नेत्रद्वारा एव ज्ञातुं शक्नोति, तदपि तदेव अस्ति तस्य प्रज्ञाचक्षुः। अतः एतेषां कृते प्रज्ञाचक्षुः इति उच्यते। तस्मात् एव, यतः चर्मचक्षुः कार्यं न करोति, तस्मात् प्रज्ञाचक्षुः तु कार्यं करोत्येव। अतः प्रज्ञाचक्षुः इति अभिधानमपि तेषां भवति। एवं एतत् कथं संभवति? वयं गतप्रकरणे एतस्मिन् विषयेपि चर्चितवन्तः। तमक्रतुः पश्यति वीतशोकः धातुप्रसादात् महिमानम् आत्मनः। अर्थात् एतत् कथं भवति, कथं पश्यति? धातुप्रसादात्, धातुप्रसादात् आत्मनः महिमानं पश्यति। धातुप्रसादात् इत्युक्ते इन्द्रियाणां, मनसा अथवा मनसः अथवा बुद्धेः एतेषां प्रसादात्, कृपया। अर्थात् चक्षुः, येन चक्षुषः इतस्ततः यत्किमपि दृष्ट्वा मनसि अन्यथा भावमानयामः, तस्मात् रागद्वेषः उत्पद्यते। अमुकं द्रष्टुम् इच्छामः, अमुकं द्रष्टुं न इच्छामः, अमुकं श्रोतुम् इच्छामः, अमुकं श्रोतुं न इच्छामः। अमुकः वदति चेत् बहु रोचते, अमुकः वदति चेत् कोपः उत्पद्यते। किमर्थं? रागद्वेषादि प्राप्तिः तत्र जाता अस्ति। अतः एवं एकैकां क्रियां पश्यामः चेत्, परन्तु एषः एतदेव चक्षुः यदि रागद्वेषरहितः अस्ति तर्हि तदानीम् एते भावाः न तु तदर्थम् आकर्षणं न च तस्मात् पलायनम्, एतदुभयमपि न भवति। परन्तु चक्षुषि एषः भावः कदा आगच्छेत्?
श्रोत्रयोर्मध्ये अपि श्रोत्रेषु एषः भावः कदा आगच्छेत् त्वगिन्द्रियेषु अपि एषः भावः कदा आगच्छेत् यदा मनः शुद्धं मनसः शुद्धिः कदा भवति बुद्धिः शुद्धा बुद्धिः शुद्धा इत्युक्ते अंतःकरणं शुद्धं यस्य अंतःकरणं हृदयं शुद्धं भवति तस्य सर्वमपि शुद्धं भवति अतः उच्यते हृदयं शुद्धं चेत हस्तौ शुद्धौ अर्थात ताभ्यां हस्ताभ्यां सह परपीडनं न करोति चौर्यं न करोति अन्यान् न पीडयति यदि हृदयं शुद्धं तर्हि अतः अंतःकरणस्य शुद्धिः अंतःकरणस्य शुद्धिः यदा भवति कदा भविष्यति कर्मणा तपसा यज्ञेन दानेन तपसा अनाशकेन तेन भवति यज्ञदान तपः तपांसि पावनानि मनीषिणाम् इति भगवद्गीतायाम् उक्तं तादृशकर्मभिः निष्कामकर्मभिः अतः कर्माणि कथं भविष्यन्ति इन्द्रियादीनां द्वारा अतः इन्द्रियादीनां द्वारा शुद्धेन्द्रियैः शुद्धभावैः यदि कर्माणि भवन्ति तर्हि तदेव अस्ति धातुप्रसादः शुद्धमनसा धातुप्रसादः शुद्धहृदयेन इति धातुप्रसादः एवं धातुप्रसादेन इन्द्रियाणां मन आदीनां प्रसादेन प्रसादेन इत्युक्ते कृपया तद्भावेन किं भवति आत्मनः महिमानं पश्यति तस्य आत्मनः अर्थात प्रत्येकमपि व्यक्तिः स्वस्य आत्मनः महिमानं पश्यति यदा आत्मनः महिमानम् इत्युक्ते आत्मनः महिमा इत्युक्ते आत्मा तु स्वयं अजः अविनाशी अव्ययः इति आत्मनः स्वरूपं महिमानं यदा पश्यति तदा अहं कः इति तस्य बोधः भवति अतः तेन वीतशोकः भवति वीतशोकः अर्थात् संसारबन्धनात् मुक्ति एव शोकः रागः द्वेषः शोकः मोहः एते सर्वे तस्य निर्गच्छन्ति इति तात्पर्यम् अर्थात् अज्ञानचक्षुद्वारा एव जगद्दर्शनं ज्ञानचक्षुद्वारा जगत् नास्ति एव यदस्ति तत् ब्रह्म मात्रमेव तस्मादेव दृष्टि प्राप्यते ईशावास्यम् इदगुं सर्वं यत्किञ्चित् जगत्यां जगतिति एवम् उक्त्वा अग्रे पुनः तदेव आत्मस्वरूपं यदस्ति तत् कथं प्राप्तव्यम् इति पुनः एकवारं स्मारयति अग्रिमश्लोकः श्रवणादिभिरुद्दीप्तो श्रवणादिभिर्दीप्तो ज्ञानाग्निपरितापितः ज्ञानाग्निपरितापितः जीवः सर्वमलान् मुक्तः स्वर्णवद्योतते स्वयं श्रवणादिभिर्दीप्तो ज्ञानाग्निपरितापितः जीवः सर्वमलान् मुक्तः वर्णवते स्वयं श्रवणादिभिः उद्दीप्तः ज्ञानाग्निपरितापितः जीवः सर्वमलान् मुक्तः स्वर्णवत् द्योतते स्वयं जीवस्यैव विशेषणानि सन्ति जीवः श्रवणादिभिरुद्दीप्तः जीवः इति अन्वयः ज्ञानाग्निपरितापितः जीवः सर्वमलान् मुक्तः जीवः स्वर्णवत् स्वयं द्योतते इति एवं प्रकारेण तस्य अर्थः ज्ञातव्यः भवति अतः जीवः जीवु प्राणधारणे इति जीवः उच्यते जीवः इत्युक्ते आत्मा जीवः इति यदा वदामः तदा
जीव्यते जीवति प्राणान् धारयति तस्मादेव जीवः इति पदं प्राप्यते नाम। परं प्राणान् धारयति इत्युक्ते तस्य मूलतः विचारं कुर्मः चेत् जीवः इत्युक्ते आत्मा एव। आत्मा इत्युक्ते चैतन्यम्। चैतन्यम् इत्युक्ते ब्रह्म। ब्रह्म एव चैतन्यमिति उच्यते। चैतन्यमेव आत्मा इति स्पष्टं स्मरणीयं सदा सर्वदा। आत्मा इत्युक्ते चैतन्यम्। चैतन्यम् इत्युक्ते ब्रह्म। अर्थात तदेव ब्रह्म चैतन्यम् इत्यपि उच्यते। चैतन्यं चितिः चेतनः इत्यादि रीत्या उच्यते। चैतन्यं नपुंसकलिंगे, चितिः स्त्रीलिंगे, चेतनः पुल्लिंगे। तदेव ब्रह्म स्त्रीलिंगे, नपुंसकलिंगे, पुल्लिंगे अर्थात त्रिषु लिंगेषु उच्यते। त्रिषु लिंगेषु उच्यते इत्युक्ते तस्य एकमपि लिंगं नास्ति, अतः कस्मिन्नपि लिंगे वक्तुं शक्यते। तदेव ब्रह्म। अतः तच्चैतन्यमेव चेतनः एव आत्मा। आत्मा एव जीवः इति उच्यते। कथम् इति? अहंकारेण अभिमानेन तादात्म्यं प्राप्य। वयं बहुवारं स्मृतवन्तः। तदर्थं जीवः इत्युक्ते त्रयाणां समूहः अस्ति। के सन्ति? तत्र अधिष्ठान चैतन्यम् इति एकः, अधिष्ठान चैतन्यम् अनन्तरम् अंतःकरणम्, अंतःकरणे जायमानम् अधिष्ठान चैतन्यस्य आभासः अर्थात चिदाभासः इति एतत्त्रयम् तत्संघो जीव उच्यते। चैतन्यं यदधिष्ठानं लिंगदेहश्च यः पुनः चिच्छाया लिंगदेहस्था तत्संघो जीव उच्यते। एतदेव जीवः इति। अधिष्ठान चैतन्यं, चैतन्यं यदधिष्ठानम् अर्थात यत् अधिष्ठान चैतन्यम् अस्ति तत् एकम्। लिंगदेहश्च यः पुनः, पुनः द्वितीयं किं? लिंगदेहः। लिंगदेहः इत्युक्ते सूक्ष्मदेहः अर्थात तद्मूलम् अंतःकरणमित्येव उच्यते। अंतःकरणं सूक्ष्मदेहः। अनन्तरं चिच्छाया लिंगदेहस्था। तस्मिन् देहे स्था, देहे तिष्ठतीति देहस्थं, देहस्था चिच्छाया। चिच्छाया इत्युक्ते चैतन्यस्य आभासः, चिदाभासः, चैतन्यस्य प्रतिबिम्बनम्। एतत्त्रयम् एव तत्संघो एतत्त्रयम् जीवः इति उच्यते। मेलयित्वा तस्य नाम अस्ति जीवः। अर्थात एतस्मिन् विचारं कुर्मः चेत् चैतन्यम् एकमेव अस्ति, अन्यत् सर्वं किमस्ति? आरोपितम् अस्ति, मायायाः कार्यमस्ति। लिंगदेहः मायायाः कार्यमस्ति, माया द्वारा माया निर्मितमस्ति। अतः माया निर्मितं मायिकम्। मायिकम् इत्युक्ते अस्ति इति वस्तुतः नास्ति एव, तदेव। अर्थात विचारेण मिथ्या सिद्ध्यति इति माया। एवं एतदस्ति। आहत्य एषः जीवः, एषः जीवः स्वस्य चैतन्य स्वरूपं कदा प्राप्नोति? अत्र उदाहरणं दत्तमस्ति। स्वर्णवत् द्योतते। यथा सुवर्णमस्ति, गोल्ड, सुवर्णस्य आभरणमस्ति, आभूषणं,
प्रतिदिनं तस्य उपयोगेन बहूनि वर्षाणि उपयोगः क्रियते चेत् तत्र कदाचित् तस्य मूलरूपं न दृश्यते, मलिनं भवति। ग्रामेषु तु अहं पश्यामि, नगरेषु किं न जानामि, बहव्यः महिलाः सन्ति अथवा पुरुषाः, तेषाम् आभूषणानि पश्यामः चेत् वास्तविकं किमस्ति इति कदाचित् ज्ञातुं न शक्यते, परन्तु किञ्चित् दृष्ट्वा सुवर्णम् अस्ति इति ज्ञातुं शक्यते। तदेव स्वीकृत्य यदि अग्नौ स्थाप्यते तदा पुनः तस्मिन् यत् मलमस्ति तत्सर्वं निर्गच्छति। ज्वलनेन सुवर्णमात्रमेव तिष्ठति, तत् सुवर्णं पुनः प्रकाशते, द्योतते। तथैव अत्रापि आत्मनः अपि एषा एव स्थितिः अस्ति। एतस्मिन् आत्मनि अंतःकरणं तेन प्रमातृत्वं, तस्मिन् प्रमातरि अंतःकरणे बुद्धिः, अतः अहंकारः अहमिति, तस्मिन्नेव अंतःकरणे मनः, अतः संशयाः विकल्पाः भिन्न भिन्न रूपेण, तस्मिन्नेव अंतःकरणे इंद्रियाणि, अतः अहं पश्यामि, अहं शृणोमि, अहं वदामि, एवं ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि, एतानि सर्वाणि एकमेकं स्वीकृत्य प्रथमं तु अहम् अस्मि, अनन्तरम् अहं करोमि, अनन्तरम् अहमेव विचारयामि, एतदेवम् एतदेवम्, अनन्तरम् अहं पश्यामि, अहं शृणोमि, ज्ञानेन्द्रियाणि स्वीकृत्य, अनन्तरम् अहं गच्छामि, अहम् आनयामि, कर्मेन्द्रियाणि स्वीकृत्य, अनन्तरं स्थूलदेहं प्रति, अहं गौरः, अहं कृष्णः, अहं स्त्री, अहं पुरुषः, एवम् एकैकम् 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 एकैकं कृत्वा तदेव उच्यते अधिककञ्चुकप्रवेशः। बहुवस्त्राणां धारणम्, एकं कञ्चुकं, तस्य उपरि द्वितीयं कञ्चुकं, तृतीयं कञ्चुकं, चतुर्थं कञ्चुकं, पंचमं कञ्चुकम्, अधिककञ्चुकप्रवेशः, अर्थात् बहुवस्त्रधारणम्, एवम् एषा स्थितिः भवति। तस्मात् एषः जीवः, अर्थात् आत्मा जीवः इति, अन्ततो गत्वा जीवति इति स्वीकृत्य जीवः गतः, मरणं प्राप्नोति, स्वर्गं गतः इति एतस्य संबोधनं भवति। एषः जीवः स्वर्णवत्, यथा स्वर्णम् अग्नौ, तथैव एषः जीवः ज्ञानाग्नौ। ज्ञानाग्नौ इत्युक्ते ज्ञानाग्निः, ज्ञानरूप अग्नि यदा एतस्य बुद्धौ अंतःकरणे प्रज्वलति, प्रदीप्तः भवति। कथं? श्रवणादिभिः। श्रवणं, शास्त्रश्रवणं करोति, आदिपदेन श्रवणस्य कृते पूर्वमपि स्थितिः यथा भवेत्, अतः कर्माणि, निष्कामकर्माणि, भक्तिः, जप तप पूजा पाठः, दानं धर्म कर्म, तीर्थयात्रा, एतत् सर्वं कृत्वा अन्तः शुद्धि, पुनः शास्त्रश्रवणं, शास्त्रश्रवणे उपनिषत् श्रवणं, तस्मात् बोधः, पुनः तस्य बोधस्य अपि स्थिरता, आहत्य मननं निदिध्यासनम् इत्यादिभिः ज्ञानाग्निः परिदीप्तितः भवति, प्रकाशितः भवति। अर्थात् ज्ञानाग्निः तस्य ज्ञानरूपः अग्निः तस्य प्रज्वलितः भवति। तस्मिन् ज्ञानाग्नौ तस्य रागद्वेषादिकाः सर्वे भस्मीभूताः भवन्ति, हृदयं निर्मलं शुद्धं भवति, सर्वमलान् मुक्तः, सर्वमलभिः मलान्, सर्वमलैः, मलैः इत्युक्ते सर्वदोषैः रागद्वेषादिभिः मलैः सह मुक्तः भवति, स्वयं द्योतते इति एषः क्रमः अस्ति। अतः एतेन क्रमेण अस्माभिः सदा सर्वदा श्रवणं मननं निदिध्यासनम् एतत् करणीयम् इति सूच्यते। एवम् इति सूचयित्वा अग्रे अग्रिमश्लोकः।
हृदाकाशोदितो ह्यात्मा हृदाकाशोदितो ह्यात्मा बोधभानुस्तमोपहृत् सर्वव्यापी सर्वधारी भाति भासयतेऽखिलम् हृदाकाशोदितो ह्यात्मा सर्वव्यापी सर्वधारी भाति हृदाकाशोदितः हि आत्मा बोधभानुः तमः अपहृत् सर्वव्यापी सर्वधारी भाति भासयते अखिलम्। यथा भानुः, भानुः अर्थात सूर्यः, यथा सूर्यः तमः अपहृत्। कदा? उदितः सूर्यः। अस्तः सूर्यः अंधकारं न अपहरति, उदितः सूर्यः अंधकारम् अपहरति। अतः सूर्योदयादारभ्य अंधकारः न तिष्ठति, पुनः यदा सूर्यास्तः भवति अंधकारः प्रसरति। तात्पर्यं किमस्ति? उदितः सूर्यः, उदितः सूर्यः किं करोति? तमः अपहृत्, अर्थात अंधकार अपहरणं करोति, अपहरति। तथैव आत्मा अपि, आत्मा अपि कदा मलान् नाशयति, कदा दोषान् नाशयति? यदा बोधभानुः उदितः भवति। बोधभानुः अर्थात ज्ञानसूर्यः। आत्मनि अपि अज्ञानम् इति अंधकारः। अतः गुरुः इत्यस्य व्याख्या क्रियते। गु इति अंधकारः, रु इति प्रकाशः। अंधकारम् अपहृत्य प्रकाशं प्रति नयति इति गुरुः इति व्याख्या क्रियते। अर्थात अंधकारम् अपहरति इत्युक्ते किम्? अस्माकं कृते टार्च दर्शयति, दीपं हस्ते स्वीकृत्य आगच्छति, आगच्छतु शिष्य अहं दीपं दर्शयामि, भवान् मया सह भवान् यदा गच्छति माम् आह्वयतु, अहं दीपं दर्शयामि, भवान् गमिष्यति। एवं करोति वा? न। अर्थः कः अस्ति? तात्पर्यं किमस्ति? ज्ञानं प्रज्वालयति। अतः ज्ञानदीपः ज्ञानं किं करोति? ज्ञानम् अज्ञाननाशनं करोति। अज्ञानमेव अंधकारः, ज्ञानं प्रकाशः। अतः अज्ञाननाशनाय अंधकारनाशनाय प्रकाशः यथा, अज्ञाननाशनाय ज्ञानम्। अतः ज्ञानम् इति प्रकाशः इति उच्यते। एतस्मादेव सर्वत्र प्रार्थना अपि क्रियते। अंधकारात् प्रकाशं प्रति नयतु इति प्रार्थना सन्ति। तमसो मा ज्योतिर्गमय, तमसा ज्योतिर्गमय, मा इत्युक्ते मां, तदेव तात्पर्यमस्ति। अंधकारात् प्रकाशं प्रति नयतु अर्थात अज्ञानात् ज्ञानं प्रति नयतु इत्यर्थः। अतः बोधभानुः उदितः बोधभानुः हृदाकाशोदितः। कुत्र उदितः भवति? हृदाकाशे, हृदये, हृदये बुद्धौ अंतःकरणे। यदा बोधभानुः उदितः भवति तदा अहम् इति तस्य सम्यक् बोधः भवति। अन्यथा आत्मा तु सदा सर्वदा विद्यते। सूर्यः प्रातः काले यदा उदेति तदा रात्रौ सूर्यः नष्टः आसीत् वा आसीत् वा? आसीत् एव, अस्माकं समक्षं न आसीत्।
लोकस्य एतस्मिन् भागे न आसीत्, अन्यस्मिन् भागे आसीत्। तथैव आत्मा, उदितः आत्मा इत्युक्ते यदा बोधः बोधभानुः अर्थात् बोधभानुः ज्ञानसूर्यः उदितः इत्युक्ते ज्ञानसूर्यः उदितः आत्मा इत्युक्ते किम्? आत्मा एतस्मात् पूर्वं न आसीत् इति नास्ति, आसीत्। अतः अस्माकं सर्वव्यवहाराः सन्ति। परन्तु कथमस्ति, इदानीम् अन्धकारपूर्णमस्ति इत्युक्ते यथा अंधकारे न दृश्यते तथैव अज्ञानकारणात् मम एव स्वस्य बोधः नास्ति। अहं कः इति बोधः नास्ति इत्युक्ते बोधः तु अस्ति, अहं प्रसादः इति उच्यते। भिन्न भिन्न नामानि सन्ति, अहम् अक्षयानन्दः इति उच्यते। बोधः नास्ति इति कथं वक्तुं शक्यते? सः बोधः न वास्तविकः, तत्तु देहम् अधिकृत्य बोधः अस्ति। वास्तविकस्वरूपं किम् इति तद् यदा ज्ञायते तदा एव बोधः बोधः भवति, अन्यथा बोधः इति नैव वक्तुं शक्यते। अतः बोधभानुः यदा उदितः भवति, अर्थात् एवं श्रवणादिभिः, पूर्वं यदुक्तं श्रवणादिभिः यदा तस्य बोधभानुः उदितः भवति, प्रकाशिता भवति, आत्मज्ञानं प्राप्नोति। आत्मज्ञानं प्राप्य सः स्वस्य स्वरूपम् अवगच्छति। स्वरूपं यदा अवगच्छति तदा स्वरूपेण सर्वव्यापी, अहं सर्वव्यापी अस्मि इत्युक्ते मम पुरतः विद्यमानं यत् किमपि अस्ति तद् मत्तः भिन्नं नास्ति। देहदृष्ट्या भिन्नम् अस्ति, आत्मदृष्ट्या किमपि भिन्नं नास्ति। अहं देहं स्वीकृत्य यदा विचारयामि तर्हि भवत्याः देहः, भवतः देहः, परन्तु आत्मानं स्वीकृत्य यदा विचारयामि तदा अहमेव त्वं, त्वमेव अहम्। तदानीं त्वयि च मयि च भेदः नास्त्येव, एकमेव चैतन्यं सर्वत्र विद्यमानमस्ति। अतः सर्वव्यापी, सर्वधारी, सर्वधारी इत्युक्ते सर्वान् धारयति इति सर्वधारी इत्युक्ते सर्वेषाम् अधिष्ठानम् अहम्, अहमेव सर्वं धरामि। जगत् सर्वं कुत्र अस्ति? मयि अस्ति। हिमालयः कुत्र? मयि। गंगा कुत्र प्रवहति? मयि। अमेरिका कुत्र अस्ति? मयि। सूर्यः कुत्र अस्ति? मयि। अतः अहं भानुरभवं सूर्यश्च इति वामदेवः, वामदेव ऋषिः गर्भे इतोपि भूमौ न, भूमिं न आगतवान् एव, भूमिं न प्राप्तवान्, गर्भे उदरे एव मातुः उदरे किं वदति? सूर्यश्च अहं भानुरहम्, अहं भानु, अहं सूर्यश्च चन्द्रश्च इति रीत्या वदति। अहं भानुः, अहं सूर्यः, अहं मनुरभवम्, अहमेव मनुः आसम्, अहमेव ब्रह्मा आसम्, अहमेव जगत् सर्वम् इत्युक्ते स्वयमेव सः अहमेव आसम् इत्युक्ते तस्य बोधः बोधभानुना, बोधप्रकाशेन, बोधज्ञानेन सः वदति। आत्मज्ञानद्वारा यदा एकमेव ब्रह्म चैतन्यं सर्वत्र अस्ति, देहदृष्ट्या एकं कदापि न शक्यते इति स्मरणीयम्। देहदृष्ट्या उपाधिदृष्ट्या एकत्वं कदापि न संभवति। अतः वृथा पीडनं न प्राप्तव्यं, पीडा न प्राप्तव्या। आत्मदृष्ट्या एव सर्वमेकमस्ति, चैतन्यदृष्ट्या एव सर्वमेकमस्ति, एकमेव चैतन्यमिति। अतः सर्वव्यापी, सर्वधारी, सर्वान् अहं धरामि, अर्थात् अहमेव अधिष्ठान ब्रह्म, ये ब्रह्म यदस्ति तदेव अहमिति, अहमेव तद्रूपेण। एवं भासयते अखिलं, स्वयं भाति अखिलं च जगत् भासयते, अर्थात स्वयं एवं आत्मज्ञान प्रकाश, आत्मज्ञानेन प्रकाशितः तस्य संपूर्णं जगत् अपि एवमेव प्रकाशितं भवति। अर्थात स्वयं भाति जगत् च भासयते, प्रकाशयति, तत्सर्वं संपूर्णं ब्रह्म, ब्रह्माण्डं यत्किमपि अस्ति तद् ब्रह्ममात्रमिति। एवम् उक्त्वा इदानीं समारोपं प्रति भगवान् शङ्कराचार्यः अन्तिमं श्लोकं निर्दिशति।
दिग्देशकालाद्यनपेक्ष सर्वगम् सर्वगम् शीतादिहृन्नित्यसुखं निरञ्जनम् निरञ्जनम् यः स्वात्मतीर्थं भजते विनिष्क्रियः स सर्ववित् सर्वगतो मृतो भवेत् दिग्देशकालाद्यनपेक्ष्य सर्वगम शीतादिहृत नित्यसुखम निरंजनम यः स्वात्मतीर्थम भजते विनिष्क्रियः सः सर्ववित् सर्वगतः अमृतः भवेत्। दिग्देश कालादि अनपेक्ष्य अर्थात यदा आत्मतीर्थम भजते विनिष्क्रियः सन् आत्मज्ञानं प्राप्य पूर्वोक्तम तदनुसारम आत्मज्ञानं प्राप्य आत्मसाक्षात्कारं कृत्वा तस्य स्थितिः कथं भवति? सर्व स्थितिभ्यः निरपेक्ष स्थितिः भवति तस्य। अर्थात दिक् का दिक्, देशः कः देशः कः भूभागः, अत्र वा तत्र वा अन्यत्र वा, एतस्मिन् स्थाने तस्मिन् स्थाने, पूर्व दिशा उत्तर दिशा पश्चिम दिशा, तस्य एकमपि वास्तुशास्त्रं तं न पीडयति। कदा कुत्र प्रस्थानं करणीयं कुत्र न करणीयं दिशा सूचकम् इति शास्त्रेषु अस्ति। अमुक दिने अमुक दिक् प्रति अमुक दिशं प्रति न गन्तव्यं, तत्र हानिः भवति, अतः दिशा सूचकम् इति उच्यते। एवं केषां कृते अस्ति यैः किमपि प्राप्तव्यम्, अर्थात अज्ञानिनां कृते अस्ति। अयं ज्ञानी एतेन किमपि प्राप्तव्यं नास्ति, अतः कुत्र हानिः? एतस्य कृते दिक् सदृशं किमपि नास्ति, सर्वं ब्रह्ममात्रमेव अस्ति, ब्रह्म विहाय किमपि नास्ति। एतस्य कृते देशः अपि, देशः इत्युक्ते देशसदृशं किमपि नास्ति, परमात्मनः एव स्वरूपं सर्वं। कालः कालसदृशं किमपि नास्ति, कालनिरपेक्षम् अस्ति। कालः अपि व्यवहाराय अस्ति। सूर्यम् अधिकृत्य सूर्यस्य दिनं रात्रिम् सूर्यस्य गमनागमनम् अधिकृत्य यस्मिन् भागे सूर्यस्य प्रकाशः न भवति तत्र रात्रिरिति उच्यते, यस्मिन् भागे सूर्यस्य प्रकाशः भवति तत्र दिनमिति उच्यते। अतः सूर्यम् अधिकृत्य रात्रिदिनमिति व्यवहारः, रात्रिदिनम् अधिकृत्य अहोरात्रमिति व्यवहारः, अहोरात्रम् अधिकृत्य सप्ताहः मासः वर्षं
इति व्यवहारः। पुनः ऋतवः सन्ति, ऋतून् अधिकृत्य अमुकमासानाम् एकः समूहः, वर्ष ऋतुः, ग्रीष्म ऋतुः इत्यादि ऋतवः भवन्ति। सर्वोऽपि व्यवहारः तदनुसारं भवति, तदधिकृत्य भवति। परन्तु आत्मनि परमात्म चैतन्ये एतत् किमपि नास्ति एव। तर्हि कुत्र ऋतुः, कुत्र कालः, कुत्र दिक्, कुत्र दिशा, का दिक्, कः भूभागः, किमपि नास्ति, सर्वं ब्रह्ममात्रमेव अस्ति। अतः दिक् देश कालादि अनपेक्ष्य कीदृशमस्ति? शीतादिहृत्, शीतादिहृत् अर्थात शीत उष्ण इति द्वन्द्वं, शीतोष्णम् आदिपदेन सर्वविधद्वन्द्वं, हृत्, हृत् अर्थात हरितं हृतं, तस्य कृते एकमपि द्वन्द्वं वास्तविकं नास्ति। सुख दुःखम् इति द्वन्द्वम्, एवं शीतोष्णं सुख दुःखम् इत्यादिकम् एतानि यानि द्वन्द्वानि सन्ति तानि द्वन्द्वानि अपि तस्य कृते न सन्ति। एतत् ज्ञानम् आत्मबोधः एतत् सर्वमपि अपहरति। अर्थात शीतादिहृत् नित्य सुखम निरंजनम सर्वगम स्वात्मतीर्थम भजते विनिष्क्रियः सन् सः कीदृशं सुखम नित्य सुखम, पदार्थेभ्यः प्राप्यमाणं सुखम अनित्यं सुखम अस्ति। पदार्थः समाप्तः, सुखम समाप्तम्। पदार्थः उत्पन्नः, पदार्थः समाप्तः भविष्यति, तत्सर्वमपि अनित्यं। नित्य सुखम तो परमात्म चैतन्यम एव, तदेव आनंद स्वरूपम अस्ति, तदेव नित्य सुखम अस्ति। तद नित्य सुख स्वरूपम इदानीम एतस्य आत्म साक्षात्कारानन्तरम्। अतः सः सर्वगम सर्वव्याप्तं परमात्मा यदस्ति, व्याप्तः परमात्मा तदेव तस्मिन् एव, अर्थात एतत् किमस्ति? आत्मतीर्थम् इत्यस्य विशेषणानि सन्ति। एतत् आत्मतीर्थं कुत्र अस्ति? सर्वत्र, अर्थात यत्र अस्ति तत्रैव तस्य तीर्थं, तत्रैव प्रयागराजः। एवं निरञ्जनम्, निरञ्जनम् इत्युक्ते निरञ्जनम् अर्थात रागद्वेषादि रहितं, शुद्धं, कालुष्य रहितम्। आत्मा स्वयं शुद्धः, नित्य शुद्ध बुद्ध मुक्त स्वभावः अयम् आत्मा, अयं निरञ्जनः। विनिष्क्रियः सन् अर्थात एतस्य कृते कर्तुं किमस्ति? किमपि प्राप्तव्यं नास्ति। प्राप्तव्यं चेत् कर्माणि भवन्ति। आत्मस्वरूपे एव तिष्ठति। विनिष्क्रियः सन् स्वात्मतीर्थं भजते। किं भजते? स्वात्मतीर्थं। तस्य आत्मा एव तीर्थं। तीर्थम् इत्युक्ते तीर्यते अनेन इति तीर्थम्, तीर्यते अनेन इति तीर्थम्। यत्र गत्वा वयं संसारात् मुक्तः भवामः, पापात् मुक्तः भवामः, तदेव तीर्थं। तीर्थस्थानेषु पापमुक्तिः इति सूच्यते, अतः तीर्यते अनेन इति तीर्थम्। आत्मतीर्थम्, आत्मा एव तीर्थमिति आत्मतीर्थम्। यथा वाराणसी काशी इति तीर्थम्, अयोध्या इति तीर्थम्, रामेश्वरम् इति तीर्थम्, प्रयागराजः इति तीर्थम्। आत्मा इति तीर्थम्, तस्य आत्मा एव तीर्थमस्ति। तस् आत्मतीर्थं भजते, अर्थात आत्मतीर्थमेव आश्रयते, तस्मिन्नेव तिष्ठति। तस्य एतदेदात्मतीर्थं तदात्मतीर्थं कस्मिन् देशे, कस्मिन् काले, कस्मिन् समये कापि बाधा नास्ति, सर्वं निरपेक्ष भवति। एवं आत्मतीर्थं यदा भजते, कदा भजते? आत्मसाक्षात्कारं प्राप्य, आत्मज्ञानं प्राप्य,
आत्मज्ञानं कदा प्राप्यते? पूर्वं यथा उक्तं तथा सः सर्ववित् सर्वगतः अमृतः भवेत्। सर्ववित् अर्थात सर्वम अपि जानाति, ब्रह्म एव सर्वमस्ति। सर्वम इत्युक्ते किं? ब्रह्म। सर्वं खल्विदं ब्रह्म श्रुतिः अस्ति। खलु इदं सर्वं ब्रह्म। सर्वमिति किमस्ति? ब्रह्म एव अस्ति। ब्रह्म जानाति चेत् सर्वं जानाति वा न जानाति? एकेनैव विज्ञातेन सर्वं विज्ञातं भवति। एतदेक एकमात्मतत्त्वं यदि विजानाति तर्हि तेन ज्ञातुं न किमपि अवशिष्यते। अतः सर्ववित् ब्रह्मवित् सर्वगतः अर्थात सर्वत्र ब्रह्म चैतन्यमेव अस्ति, प्राप्तः अस्ति। अतः कुत्र गन्तव्यं तेन? अहमेव सर्वत्र अस्मि चेत् मया कुत्र गन्तव्यं? कस्मिन् देशे यात्रा करणीया? नास्ति कुत्रापि। अतः सर्वगतः अमृतः भवेत्। अमृतः भवेत् इत्युक्ते पुनः मरणधर्म न भवति इत्युक्ते संसारात् संसारे पुनर्जन्म प्राप्तिः तस्य न विद्यते, न भवति। एवं एषः आत्मतीर्थं यदा भजते, आत्मतीर्थं भजते अर्थात स्वात्मनि एव तिष्ठति, तदेव उच्यते ब्रह्म प्राप्य ब्रह्मैव भवति। ब्रह्मवित् ब्रह्म एव भवति। ब्रह्म एव भवति इत्युक्ते अनात्मसु तस्य क्रीडा नास्ति। अतः एषा स्थितिः अस्ति देहे विद्यमानः अहंकारं प्राप्य जीवः यदुच्यते तस्य आत्मबोधानन्तरस्य स्थितिः। आत्मबोधः कदा प्राप्यते? आत्मबोधः आत्मबोधः इत्युक्ते आत्मज्ञानम्। आत्मज्ञानम् इत्युक्ते आत्मनः विषये यदा जानाति तद् ज्ञात्वा एव तस्य आत्मबोधः भवति। आत्मबोधाय तेन किं करणीयं भवति? श्रोतव्यं, श्रवणं करणीयं भवति। यतः आत्मनः विषये कुत्र बोधः प्राप्यते, कुत्र उपदिश्यते? शास्त्रेषु। शास्त्राणि कानि? वेदशास्त्राणि, अस्माकं वेदाः। वेदेषु उपनिषत्सु तत्र वेदानाम् उपनिषदाम् अध्ययनेन अथवा उपनिषदं वेदान् वा अधिकृत्य निर्मिताः पुराणादिग्रन्थाः, स्मृतयः, यथा भगवद्गीता स्मृतिग्रन्थः, भगवद्गीतादिग्रन्थाः, तेषां श्रवणेन ज्ञानम् उत्पद्यते। श्रवणेन ज्ञानं भवति। एकवारं शृणोति चेत् अमुक वस्तु एवं निर्मीयते इति शृणोति चेत् तस्य ज्ञानं भवति, परन्तु तस्य प्रयोगः करणीयः। पाकस्य किमपि एकं पठितं केनचित्, यथा एकादश्याः दिने भोक्तुं पदार्थाः बहु अल्पाः भवन्ति। अतः कदाचित् उच्यते साबूदाना बटकं करोतु, साबूदाना वडा। साबूदाना वडा करणीयं चेत् कथं करणीयं? प्रचलितं तु नास्ति, सर्वसामान्यं नास्ति। मेन्दुवडा कर्तुं शक्यते, इडली कर्तुं शक्यते, सामान्यम् अस्ति, प्रायः कुर्वन्ति। यः न करोति सः पठति। तथैव साबूदाना वडा करणीयं, वटकं करणीयं चेत् कथं करणीयम् इति ज्ञातव्यं भवति। यः जानाति सः एकवारं वदति, विधिं श्रुत्वा अवगच्छामः खलु। ज्ञानम् अभवत्, श्रवणेन ज्ञानं भवति। तथैव ब्रह्म विषये, आत्मनः विषये श्रुत्वा ज्ञानम् उत्पद्यते एव, परन्तु उत्पन्नं ज्ञानं व्यवहाराय भवति वा? अहं ब्रह्मास्मि इति व्यवहाराय भवति? न भवति। वटकं कथं करणीयम् इति श्रुत्वा वटकं प्राप्तं, हस्ते आगतं, न आगच्छति। तदर्थं प्रक्रियाः सन्ति।
तथैव ज्ञानं प्राप्य एतत् ज्ञानं प्राप्य ज्ञानं स्थिरं यदि नास्ति, अतः स्थिरीकर्तुं केचन उत्तमाः अधिकारिणः भवन्ति, येषां कृते ज्ञानम् एकवारं प्राप्तं चेदपि तेषां तस्मिन् समये श्रवणसमये एव मननं भवति, संशयनिराकरणं भवति, तेषां बोधः भवति, आत्मसाक्षात्कारः भवति, ते ज्ञानिनः। परन्तु सर्वेषाम् अस्माकं सर्वेषाम् एषा स्थितिः नास्ति, अतः अस्माकं कृते श्रुत्वा ज्ञानं प्राप्य तद्विषये संशयाः भवन्ति, सन्देहाः भवन्ति, तेषां निराकरणं करणीयं, निराकरणार्थं मननं करणीयं भवति। मननद्वारा अर्थात् यत् श्रुतं तदेव वारं वारं चिन्तनीयं, विचारः करणीयः, किम् उपदिश्यते, गुरवः कथम् उक्तवन्तः, शास्त्राणि किं वदन्ति, तदाधारेण चिन्तनं कृत्वा कृत्वा संशयनिवृत्तिः भवति। संशयनिवृत्ति अनन्तरं ध्यानं करणीयं भवति, तदेव निरन्तरं तस्य ध्यानम् आवश्यकमस्ति। इदानीं संशयः नास्ति, परन्तु अत्र अहं देहरूपेण इति भावः अस्ति। इन्द्रियाणाम् अर्थाः भवन्ति, पीडयन्ति, देहः अस्ति, बुभुक्षादिकं भवति, तस्मात् देहभावः शीघ्रं तु न गच्छति, अहं स्त्री पुरुषः इति शीघ्रं न गच्छति, अतः तदर्थं निरन्तरं ध्यानम् आवश्यकं भवति तस्य आत्मनः स्वरूपस्य। तदेव अस्ति ब्रह्मचिन्तनं, ध्यानं, निदिध्यासनम् इति उच्यते। निदिध्यासनानन्तरं सततचिन्तनेन विपर्ययनाशाः भवन्ति, विपर्ययबुद्धिः भेदबुद्धिः गच्छति, संस्कारकारणात् अपि भेदबुद्धिः निर्गच्छति, अनन्तरम् अहं ब्रह्मास्मि इति बोधः सततं तिष्ठति। सततं यदा तिष्ठति आत्मसाक्षात्कारानन्तरमेव अहम् एष इति, एष इत्युक्ते नेत्राभ्यां पश्यामः तदेष न, अहम् इति, अहं ब्रह्म इति स्वरूपतः यदा बोधः भवति तदा एव साक्षात्कारः इति उच्यते। एवं साक्षात्कारानन्तरमेव तस्य स्थितिः भवति आत्मस्थितिः। अतः आत्मक्रीडः, आत्मारामः भवति, सः एव आत्मारामः, आत्मक्रीडः। यावत् कालपर्यन्तं तस्य देहः अस्ति तावत् कालपर्यन्तं भूमौ तिष्ठति। अर्थात् तदानीम् आत्मबोधानन्तरं देहसमाप्तिपर्यन्तं, देहत्यागपर्यन्तं तस्य यत् जीवनमस्ति तज्जीवनं तस्य मुक्तावस्था अस्ति, अतः जीवनमुक्तः इति उच्यते। स एव जीवनमुक्तः यदा देहं त्यजति, देहः समाप्तः भवति, प्रारब्धं समाप्तं, पूर्वजन्मनः यत् प्रारब्धम् आसीत्, फलकर्माणि आसन्, तेभ्यः कर्मभ्यः एव तस्य तत् फलम् आगतमासीत्, तदेव देहः प्रारब्धं, प्रारब्धं समाप्तं चेत् पुनः तस्य जन्म न भवति, नास्ति। अतः तस्य सर्वाणि अपि इन्द्रियादीनि स्वस्वकार्ये विलीनानि भवन्ति, पुनः देहः नास्ति, पुनर्जन्म नास्ति, अतः विदेह मुक्तिः इति उच्यते। एवं जीवन मुक्ता अवस्था अनन्तरं देह समाप्ति अनन्तरं विदेह मुक्तिः इति क्रमः भवति। आहत्य आत्मज्ञानेन पुनः एतस्मिन् जगति अर्थात् गर्भवासः, पुनः जननं, पुनः मरणं, कष्टं दुःखं, सुखं दुःखं, सुखं दुःखम्, एतादृश अनुभूति विषयाः सर्वे समाप्ताः तस्य भवन्ति। एतदेवस्ति आत्मज्ञानस्य फलम्। अत्र एषः ग्रन्थः समाप्तः भवति। इति श्रीमत्परमहंस परिव्राजकाचार्य इति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीमच्छंकर भगवत्पादाचार्य विरचित आत्मबोधः भगवत्पादाचार्य विरचित आत्मबोधः ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। अयं ग्रन्थः समाप्तः। अतः एषः पाठः इदानीं समाप्तः। अग्रे पुनः वयं चर्चां कृत्वा एतस्य पाठस्य विषये कः ग्रन्थः, भवतां का अपेक्षा अस्ति, भवतां श्रोतुं सज्जता अस्ति, समयं दातुं सज्जता अस्ति, अथवा एतेन समयदानेन श्रवणेन भवतां जीवने कोऽपि लाभः अस्ति, भवताम् अनुभूतिः अस्ति, एवं किमपि अस्ति चेत् अग्रे एतं क्रमं स्वीकुर्मः। अन्यथा सप्ताहे एकवारम् उपनिषद्वर्गः इदानीं कंटिन्यू अस्ति। एतस्य वर्गस्य विषये विचारं कृत्वा अनन्तरं